श्रीमदखिलाण्डकोटिब्रह्माण्डनायक श्री आञ्जनेयस्वामिनः यजुर्वेदमवधारय विषेत्वो वायवस्तो सविता प्रार्पयतु श्रेष्ठतामाय कर्मण हरिः ओं स्वस्ति ओम देवदेवोत्तमस्य देवता सार्वभौमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायक श्री आञ्जनेयस्वामिनः सामवेदप्रिय सामवेदमवधारय हरिः ओं अग्नाय हि वीतये गृणानो हव्यदातये निहोता तत्से बर्हिषिः हरिः ओं स्वस्ति ओम देवदेवोत्तमस्य देवता सार्वभौमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायक श्री आञ्जनेयस्वामिनः अथर्वणवेदमवधारय हरिः ओं शन्नो देवीरविष्टया आपो भवन्तु भीतये शय्योरविस्रवन्तु नः हरिः ओं स्वस्ति ओम देवदेवोत्तमस्य देवता सार्वभौमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायक श्री आञ्जनेयस्वामिनः उपनिषदवधारय हरिः ओमित्यग्रे व्याहरेत् नम इति पश्चात् नारायण श्रीमदखिलाण्डकोटिब्रह्माण्डनायक श्री आञ्जनेयस्वामिनः यजुर्वेदमवधारय विषेत्वो वायवस्तो सविता प्रार्पयतु श्रेष्ठतामाय कर्मण हरिः ओं स्वस्ति ओम देवदेवोत्तमस्य देवता सार्वभौमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायक श्री आञ्जनेयस्वामिनः सामवेदप्रिय सामवेदमवधारय हरिः ओं अग्नाय हि वीतये गृणानो हव्यदातये निहोता तत्से बर्हिषिः हरिः ओं स्वस्ति ओम देवदेवोत्तमस्य देवता सार्वभौमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायक श्री आञ्जनेयस्वामिनः अथर्वणवेदमवधारय हरिः ओं शन्नो देवीरविष्टया आपो भवन्तु भीतये शय्योरविस्रवन्तु नः हरिः ओं स्वस्ति ओम देवदेवोत्तमस्य देवता सार्वभौमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायक श्री आञ्जनेयस्वामिनः उपनिषदवधारय हरिः ओमित्यग्रे व्याहरेत् नम इति पश्चात् नारायण